कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवते चतुर्थस्कन्धे अथ अष्टमोऽध्यायः। मैत्रेय उवाच सनकाद्या नारदश्च ऋभुर्हंसोऽरुणिर्यति नैते ग्रहान् ब्रह्मसुता यावसन्मूर्धरेतसः मृषाधर्मस्य भार्यासीत् दम्भं मायां च शत्रुहन् असूतमिथुनं तत्तु निरतिर्जग्रहे प्रजः तयोः समभल्लोभो निकृतिश्च महामते ताभ्यां क्रोधश्च हिंसा च यद्दुरुक्ति स्वसा कलिः दुरुक्तौ कलिराधत्त भयं मृत्युं च सत्तम तयोश्च मिथुनं यज्ञे यातना निरयस्तथा संग्रहेण मया ख्यातः प्रतिसर्गस्तवानघ त्रिश्रुत्वैतत्पुमान् पुण्यं विधनोत्यात्मनोमलम् अथातः कीर्तये वंशं पुण्यकीर्ते कुरुद्वः स्वायम्भुवस्यापि मनोर्हरेरंशांशजन्मनः प्रियव्रतोत्तानपादौ शतरूपापते श्रुतौ वासुदेवस्य कलया रक्षायां जगतस्थितौ जाये उत्तानपादस्य सुनीतिसुरुचस्तयो सुरुचि प्रेयसी प्रत्युर्नेतरा यत्सुतो ध्रुवः एकदा सुरुचे पुत्रं मङ्कमारोप्य लालयन् उत्तमं नारुरुक्षन्तं ध्रुवं राज्याभ्यनन्दत तथा चिकीर्षमाणं तं सौपत्न्यास्तनयं ध्रुवं सुरुचिः शृण्वतो राज्ञः शेषमाहार्तिगर्विता न वत्सनपते धृष्णं भवानारोढुमर्हति न गृहीतो मया यत्त्वं कुक्षौ अपि नृपात्मजः बालोऽसीवतनात्मानम् अन्यस्त्रीगर्वसंभृतं नूनं वेद भवान् यस्य दुर्लभर्थे मनोरथः तपसाराध्यपुरुषं तस्यैवानुग्रहेण मे गर्वे त्वं साधयात्मानं यदीच्छसि नृपासनं। मैत्रेय उवाच मातु सपत्न्या सदुरुक्तिविद्ध स्वसन्नृषादण्डहतो यथा हि हित्वा मिषन्तं पितरं सन्नवाचं जगाम मातुप्ररुदन् सकाशं तं निःश्वसन्तं स्फुरिताधरुष्टं सुनीतिरुत्सङ्ग उदूय्य बालं निशम्य तत्पौर्मुखान्नितान्तं सा विव्यथे यद्गरितं सपत्न्या सोत्सृज्य धैर्यं विललापशोक दावाग्निनादावलतेव बाला वाक्यं सपत्न्या स्मरति सरोज श्रियादृशावास्पकलाम् उवाह दीर्घं श्वसन्ति व्रजनस्य पारम् अपश्यति बालकमाह बाला मामङ्गलं तात परेषु मंस्था भुङ्क्ते जनो यत्परदुःखतस्तत् सत्यं सुरुच्या विहितं भवान् मे यद्दुर्भगाया उदरे गृहीतः स्तन्येन वृद्धस्य विलज्जते यां भार्येति वावोढुमिडस्पतिर्माम् आतिष्ठ तत्तात विमत्सरस्त्वम् उक्तं क्षमात्रापि यदव्यलीकम् आराधयाधूक्षजपादपद्मं यदीच्छसे ध्यासनमुत्तमो यथा यशाङ्घ्रिपद्मं परिचर्य विश्वविभावनायातगुणाभिपत्ते अजोऽध्यतिष्ठत् खलु पारमेष्टं पदं जितात्मस्वसनाविवन्द्यं तथा मनुर्वो भगवान् पितामहो
यमेकमत्यापुरुदक्षिणैर्मखे इष्ट्वाभिपेते दुरवापमन्यतो भौमं सुखं दिव्यमथापवर्ग्यं तमेव वत्साश्रयभृत्यवत्सलं मुमुक्षुभिर्मृग्यपदाब्जपद्धितम् अनन्यभावे निजधर्मभाविते मनस्यवस्थाप्य भजस्व पूरुषं नान्यं ततः पद्मपलाशलोचनात् दुःखच्छिदं ते मृगयामि कञ्चन यो मृग्यते हस्तगृहीतपद्मया श्रियैतरैरङ्गविमृग्यमाणया। मैत्रेय उवाच एवं सञ्जल्पितं मातुराकारण्यार्थागमं वचः सन्नियात्मानमात्मानं निश्चक्रामपि दुःपुरात् नारदस्तदुपाकर्ण्य ज्ञात्वा तस्य चिकीर्षितं स्पृष्ट्वा मूर्धन्यग्नेन पाणिना प्राह विस्मितः अहो तेज क्षत्रियाणां मानभङ्गम् अमृष्यतां वालोऽप्ययं हृदा धत्ते यस्समातुसरद्वचः। नारद उवाच नाधुनाप्यवमानं ते सम्मानं वापि पुत्रक लक्षयाम कुमारस्य सक्तस्य क्रीडनादिषु विकल्पे विद्यमानेऽपि नय सन्तोषहेतवः पुंसो मोहमृते भिन्ना यल्लोके निजकर्मभिः परितुष्येत तस्तात तावन्मात्रेण पूरुषः देवोपसादितं यावत् वीक्षैश्वरगतिं बुधः अथ मात्रोपदिष्टेन योगो नावरुरुत्ससि यत्प्रसादं स वै पुंसां दुराराध्यो मतो मम मनय पदवीं यस्य निसङ्गेनोरुजन्मभिः न विदुर्मृगयन्तोऽपि तीव्रयोगसमाधिना अतो निर्वततामेष निर्बन्धस्तव निष्फलः यतिष्यति भवान् काले श्रेयसां समुपस्थिते यस्य यद्देव विहितं स तेन सुखदुःखयो आत्मानं तोषयन् देहि तमसः पारमृच्छति गुणाधिकान् मुदं लिप्सेत् अनुक्रोशं गुणाधमात् मैत्रीं समानादन्विच्छन् न तापेरभिभूयते। ध्रुव उवाच सोऽयं शमो भगवता सुखदुःखहतात्मनां दर्शितकृपया पुंसां दुर्दशोऽस्मद्विधैस्तु यः अथापि मे विनीतस्य छात्रं घोरमुपेयुषः सुरुच्या दुर्वचो वाणीर्न भिन्ने श्रयते हृदि पदं त्रिभुवनोत्कृष्टं जिगीषोषादुवर्त्म मे ब्रूयस्मित्पृथिवीर्ब्रह्मन् अन्यैरप्यनधिष्ठितं नूनं भवान् भगवतो योऽङ्गजपरमेष्टिनः वितुदन्नटते वीणां हितार्थं जगतोर्कवत्। मैत्रेय उवाच इत्युदाहृतमाकर्ण्य भगवान् नारदस्तदा प्रीतप्रत्याहतं बालं सद्वाक्यम् अनुकम्पया। नारद उवाच जनन्या विहितपन्था स वै निःश्रेयसस्य ते भगवान् वासुदेवस्तं भज तत्प्रवणात्मना धर्मार्थकां मोक्षाख्यं य इच्छेश्रेयमात्मनः एकमेव हरेस्तत्र कारणं पादसेवनं तत्तात गच्छ भद्रं ते यमुनायास्तटं शुचि पुण्यं मधुवनं यत्र सान्निध्यं नित्यदा हरे स्नात्वानुशवनं तस्मिन् कालिन्द्यासलिले शिवे कृतोचितानि निवसन् आत्मनः कल्पितासनः प्राणायामेन त्रिवृता प्राणेन्द्रियमनोमलं शनैर्विद्यस्याविध्यायेन मनसा गुरुणा गुरुं प्रसादाभिमुखं सस्वत् प्रसन्नवदने क्षणं सुनासं शुभ्रवं चारु कपोलं सुरसुन्दरं तरुणं रमणीयाङ्गम् अरुणोष्टेक्षणाधरं प्रणताश्रयणं नम्नं शरण्यं करुणार्णवं श्रीवत्साङ्कं घनश्यामं पुरुषं वनमालिनं शङ्खचक्रगदापद्मैरविव्यक्तचतुर्भुजं किरीटिनं कुण्डलिनं केयूरवलयान्वितं कौस्तुभाभरणग्रीवं पीतकौशेयवाससं काञ्चीकलापपर्यस्तं लसत्काञ्चननूपुरं दर्शनीयतमं शान्तं
मनोनयनवर्धनं पद्भ्यां नखमणिश्रेणां बिलसद्भ्यां समर्चतां हृत्पद्मकर्णिकाधृष्णम् आक्रम्यात्मन्यवस्थितं स्मयमानवविध्यायेत् सानुरागावलोकनं नियतेनैकभूतेन मनसा वरदर्शभम् एवं भगवतो रूपं सुभद्रं ध्यायतो मनः निर्वृत्या परया सम्पन्नं न निवर्तते जप्यश्च परमो गुह्यः श्रूयतां मे नृपात्मज यं सप्तरात्रं प्रपठन् पुमान् पश्यति खेचरान् ॐ नमो भगवते वासुदेवाय मन्त्रेणानेन देवस्य कुर्याद्द्रव्यमयीं बुधः सपर्यां विविधैर्द्रव्यै देशकालविभागवेत् सलिले शुचिभिर्माल्ये वन्यै मूलफलादिभिः शस्ताङ्कुरांशुकेशास्ये तुलस्या प्रियया प्रभुं लब्ध्वा द्रव्यमयीमर्चां क्षत्यमम्बादिषु वार्चयेत् आवृतात्मा मुनिशान्तो यत्त्वाङ्मितवन्यभुक् स्वेच्छावतारचरिते अचिन्त्यन्निजमायया करिष्यदुत्तमश्लोकस्तध्यायेद्हृदयङ्गमं परिचर्या भगवतो यावत्यपूर्वसेविता ता मन्त्रहृदयेनैव प्रयुञ्ज्यान्मन्त्रमूर्तये एवं कायेन मनसा वचसा च मनोगतं परिचर्यमाणो भगवान् भक्तिमत्परिचर्यया पुंसाममायिनां सम्यग् भजतां भाववर्धनः श्रेयोदशत्यभिमतं यद्धर्मादिषु देहिनां विरक्तश्चेन्द्रियरतौ भक्तियोगेन भूयसा तं निरन्तरभावेन भजेताद्धा विमुक्तये इत्युक्तस्तं परिक्रम्य प्रणम्य च नृपार्भक ययौ मधुवनं पुण्यं हरेश्चरणचर्चितं तपोवनं गते तस्मिन् प्रविष्टोऽन्तःपुरं मुनिः अर्हितार्हणको राज्ञा सुखासीनम् उवाच तं नारद उवाच राजन् किं ध्यायसे दीर्घं मुखेन परिशुष्यता किं वा नरिष्यते कामो धर्मो वार्थेन संयुतः राजोवाच सुतो मे बालको ब्रह्मन् स्त्रीणेनाकरुणात्मना निर्वासित पञ्चवर्षः सहमात्रा महान् कवि अप्यनाथं वने ब्रह्मन् मास्मादन्त्यर्भकं व्रकाः शान्तं शयानं क्षुदितं परिम्लानमुखाम्बुजम् अहो मे वत दौरात्म्यं श्रीजितस्योपधारय योऽङ्कं प्रेम्णारुरुक्षन्तं नाभ्यनन्दमसत्तमः नारद उवाच मामाशुचस्वतनयं देवगुप्तं विशाम्पते तत्प्रभावमविज्ञाय प्राङ्गृङ्क्ते यद्यशो जगत् सुदुष्करं कर्म कृत्वा लोकपालैरपि प्रभुः एष्यत्यचिरतो राजन् यशो विपुलयंस्तव मैत्रेय उवाच इति देवर्षिणा प्रोक्तं विश्रुत्य जगति पतिः राजलक्ष्मीमनादृत्य पुत्रमेवान्वचिन्तयत् तत्राभिषिक्तप्रेयस्तामुपोष्य विभावरीं समाहितपर्यचरत् दृश्यादेशेन पूरुषं तिरात्रान्ते कपित्थवदरासनः आत्मवृत्त्यनुसारेण मासं निन्यर्चयन् हरिं द्वितीयं च तथा मासं षष्ठेर्भको दिने तृणपर्णादिभिर्षीणै कृतान्नोऽभ्यच्चरद्विभुं तृतीयं चानयन्मासं नवमे हनि औभक्ष उत्तमश्लोकम् उपाधावत्समाधिना चतुर्थमपि वै मासं द्वादशे हनि वायुभक्षोजितश्वासो ध्यायन् देवमधारयत् पञ्चमे मास्यनुप्राप्ते जितश्वासो नृपात्मजः ध्यायन् ब्रह्मपदैकेन तस्थौस्त्राणुरिवाचलः सर्वतो मन आकृष्य हृदि भूतेन्द्रियाशयं ध्यायन् भगवतो रूपं नाद्राक्षित् किञ्चनापरम् आधारं महदादीनां प्रधानपुरुषेश्वरं ब्रह्मधारणमानस्य त्रयो लोकाश्च कम्पिरे यदैकपादेन स पार्थिवार्भक
तस्थौ तदङ्गुष्ठनपीडिता मही ननाम तत्रार्धविमेन्द्रधिष्ठिता तरीव सव्येतरत पदे पदे तस्मिन्न विध्यायति विश्वमात्मनो द्वारं निरुध्या सुमनन्यया धिया लोकानिर्श्वासं निपीडिता भृशं सलोकपाला शरणं ययुर्हरिं। देवा ऊचुः नैवं विदामो भगवन् प्राणरोधं चराचरस्याखिलसत्त्वधाम्नः विदेहि तन्नो व्रजनाद्विमोक्षं प्राप्ता वयं त्वां शरणं शरण्यं। श्रीभगवानुवाच मा भैष्टबालं तपसो दुरत्ययान् निवर्तयिष्ये प्रतियास्वधाम यतो हि वप्राणनिरोध आसीत् औत्तानपादिर्मयि सङ्गतात्मा। जय जय स्वस्ति। श्रीमद्भागवते महापुराणे पारमहंस्या संहितायां चतुर्थस्कन्धे ध्रुवचरिते अष्टमोऽध्यायः। श्रीबालकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। श्रीगोविन्दाय नमो नमः।